शनिवार विशेष श्री शनि महाराज कवच सर्व बाधा निवारण, व्यापार बाधा, वैवाहिक जीवन में शांति हेतु श्रवण। अस्य श्री शनैश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शुङ्कीलकां, शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी ग्रधस्थितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरतः प्रशान्तः। ब्रह्मा उवाच समुद्धमसयो सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौवे विदमनुत्तमां कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकां श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां मे वस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठ भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा पीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अस्य श्री शनैश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शुङ्कीलकां, शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी ग्रधस्थितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरतः प्रशान्तः। ब्रह्मा उवाच समुद्धमसयो सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौवेविदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकं श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठ भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितानो दोषान् सर्वान्नाशयते प्रभुः। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यपऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता श्रीं शक्तिः शुङ्कीलकां शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी गृधस्थितत्वासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरतः प्रशान्तः। ब्रह्मवाच समुद्धमसयो सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौवेविदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकं श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठ भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा पीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितानो दोषान् सर्वान्नाशयते प्रभुः। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शुङ्कीलकां शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी गृधस्थितत्वासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरतः प्रशान्तः। ब्रह्मा उवाच समुद्धमसयो सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौवे विदमनुत्तमां कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकां श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठ भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा पीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितानो दोषान् सर्वान्नाशयते प्रभुः। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शुङ्कीलकां शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी गृधस्थितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम साद्वरतः प्रशान्तः। ब्रह्मा उवाच समुद्धमसयो सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौवे विदमनुत्तमां कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकां श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां मे वस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठो भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा पीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितानो दोषान् सर्वान्नाशयते प्रभुः। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शुङ्कीलकां शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी गृधस्थितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम साद्वरतः प्रशान्तः। ब्रह्मा। उवाच समुद्धमसयो सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौवे विदमनुत्तमां कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकं श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां मे वस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठ भुजौ पातु महाभुजः स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा पीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यैर्निर्मितं पुरा द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितानो दोषान् सर्वान्नाशयते प्रभुः। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता श्रीं शक्तिः शुङ्कीलकां शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी गृधस्थितत्वासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरतः प्रशान्तः। ब्रह्मा उवाच समुद्धमसयो सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौवे विदमनुत्तमां कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकं श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां मे वस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठ भुजौ पातु महाभुजः स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता। कुक्षिं पात्वसितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा पीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितानो दोषान् सर्वान्नाशयते प्रभुः। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यपऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शुङ्कीलकां शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी गृधस्थितत्वासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरतः प्रशान्तः। ब्रह्मवाच समुद्धमसयो सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौवे विदमनुत्तमां कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकं श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां मे वस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठ भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा पीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितानो दोषान् सर्वान्नाशयते प्रभुः। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप्छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शुङ्कीलकां, शनैश्चरप्रीत्यर्थे पाठे विनियोगः। ॐ नीलाम्बरो नीलवपुः किरीटी गृधस्थितत्वासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम साद्वरतः प्रशान्तः। ब्रह्मा उवाच समुद्धमसयो सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौवे विदमनुत्तमां कवचं देवतावासं वज्रपञ्जरसंज्ञकां शनैश्चरप्रतीकरं सर्वसौभाग्यदायकां श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठौ भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गो पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत सूर्यसुतस्य यः। न तस्य जायते पीडा पीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतोऽपि सुपीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेद नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थो दोषान्नाशयते सदा। जन्मलग्नस्थितानो दोषान् सर्वान्नाशयते प्रभुः।